गणेशवज्रपञ्जरस्तोत्रं ध्यानं त्रिनेत्रं गजास्यं चतुर्बाहुधारं परश्वादिशस्त्रैर्युतं बालचन्द्रं नराकारदेहं सदा योगशान्तं गणेशं भजे सर्वमन्ध्यं परेशम् बिन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः देहां चतुर्विधांस्तत्त्वांस्तत्त्वाधारः सनातनः देहमोहयुतं ह्येकदन्तः सोऽहं स्वरूपदृक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः महोदरस्तथा देवो नानाबोधान् प्रतापवान् सदा रक्षतु मे बोधानन्दः संस्थो ह्यहर्निशम् साङ्ख्यान् रक्षतु साङ्ख्येशो गजाननः सुसिद्धिदः असत्येषु स्थितं मांस लम्बोदरश्च रक्षतु सत्सु स्थितं सुमोहेन विकटो मां परात्परः रक्षतु भक्तवत्सल्यात् सदैकामृतधारकः आनन्देषु स्थितं नित्यं मां रक्षसु समात्मकः विघ्नराजो महाविघ्नैर्नानाकेलकरः प्रभुः अव्यक्तेषु स्थितं नित्यं धूम्रवर्णः स्वरूपदृक् मां रक्षतु सुखाकारः सहजः सर्वपूजितः स्वं संवेद्येषु संस्थं मा गणेशः स्वस्वरूपदृक् रक्षतु योगभावेन संस्थितो भवनायकः अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः निवृत्तिरूपदृक् साक्षात् समाधिसुखे रतः योगशान्तिधरो मां तु रक्षतु योगसंस्थितं गणाधीशः प्रसन्नात्मा सिद्धिबुद्धिसमन्वितः पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः वाक्नय्यां यां यां च नैऋत्यां चिन्तामणिर्वरप्रदः रक्षतु पश्चिमे डुण्डिर्हेरम्बो वायुदिक् स्थितं विनायकश्चोत्तरे तु प्रमोदश्चेषदिकस्थितम् ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोधः स्थितं सदा सर्वाङ्गेषु मयूरेशः पातु मां भक्तिलालसः यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः परशुपाशसंयुक्तो वरदा भयधारकः इदं गणपतेः प्रोक्तं वज्रपञ्चरकं परं धारयस्व महादेव विजयी त्वं भविष्यसि य इदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायाते क्वापि भयं नानास्वभावजं यः पठेत् पञ्जरं नित्यं स ईप्सितमाप्नुयात् वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः त्रिकालं यः पठे नित्यं स गणेशः इवापरः निविघ्नः सर्वकार्येषु ब्रह्मभूतो भवेन्नरः यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवते गणपप्रियः धनं धान्यं पशून् विद्यामायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्तमैश्वर्यं पठनात् लभेत् न भयं तस्य वज्रात्तु चक्राच्चूलात् भवेत् कदा शङ्करादेर्महादेव पठनादस्य नित्यशः यं यं चिन्तयते मर्ध्यस्थं तं प्राप्नोति शाश्वतं पठनादस्य विघ्नेश पञ्जरस्य निरन्तरं लक्षावृत्तिभिरेवं स सिद्धपञ्जरको भवेत् स्तम्भयेदपि सूर्यं तु ब्रह्माण्डं वशमानयेत् एवमुक्त्वा तर्दधे मुनिसत्तमं शिवो देवादिभिर्युक्तो हर्षितः सम्बभूवः इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम 3विंशोऽध्यायः।